ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य श्रावणमासस्य च अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः, भगवन्तः पुराणपुरुषोत्तमाः, भगवन्तः रसराजप्रभवः, अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः नित्यकर्मपरायणाः नैष्ठिकाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारं परमपावनेऽस्मिन् श्रावणमासे शुक्लपक्षे पुत्रदा एकादश्यां भौमवासरे एतदनुसारम् ऑगस्ट मासस्य पंचमे दिनाङ्के पंचविंशति-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं वयं मिलित्वा विद्यामयीं यात्रां कुर्मः। मंगलाचरणपूर्वकं सत्रारम्भं च कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः अत्र प्रकरणग्रन्थेऽस्मिन् अहं पदार्थस्य निरूपणं कुर्वन्ति। अहम् इत्यस्य विविधेषु स्थानेषु विविधाः अर्थाः भवन्ति। यथा अद्य अस्माभिः तेषां विविधानाम् अर्थानां काचित् संगतिः कर्तव्या वर्तते। तेषु सर्वेषु अर्थेषु अस्माकं जीवने यः अहं शब्दः अस्ति सः कुत्र विराजते, कीदृशः अस्ति, केन भावेन वयं तद्ग्रहणं कुर्मः, तदस्माभिः स्वमूल्याङ्कनं कर्तव्यमस्ति। अध्यात्ममार्गे कदापि अन्यस्य मूल्याङ्कनं कर्तव्यं न भवति, स्वस्य मूल्याङ्कनं कर्तव्यं भवति। इति कृत्वा भगवत्पादैः चरपटपञ्जरिकायाम् अपि उक्तं वर्तते। कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः। तर्हि अत्र अस्माभिः स्वस्य विचारः कर्तव्यः वर्तते। तर्हि तत्रापि कोऽहम् इत्यत्रापि अहं पदं प्रयुक्तं वर्तते। तद्वत् अहं ब्रह्मास्मि इत्यत्रापि अहं पदं
प्रयुक्तं वर्तते। एवं च भगवद्गीतायामपि अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रित इत्यत्रापि अहम् इति पदं प्रयुक्तं वर्तते। अहमात्मा गुडाकेश इत्यत्रापि अहं पदं प्रयुक्तं वर्तते। तर्हि एवं प्रकारेण यत्र यत्र अहं पदस्य प्रयोगः कृतः अस्ति तद्वत्, किन्तु तेषु शब्देषु अर्थभिन्नत्वमस्ति। अत्र अस्माभिः अहं पदार्थनिरूपणे एकः श्लोकः अस्माभिः ज्ञातः। सर्वात्मना दृश्यमिदं मृषैव नैवाहमर्थः क्षणिकत्वदर्शनात् जानाम्यहं सर्वमिति प्रतीतिः कुतोऽहमादेः क्षणिकस्य सिद्ध्येत्। तर्हि एतस्मिन् पद्येपि जानाम्यहम्, अहं जानामि। तर्हि एतत् पदं तु अस्माभिः बहुधा प्रयुक्तम्। एतद् वाक्यमपि कदाचित् अस्माभिः स्वजीवने बहुवारम् उक्तं स्यात् यद् अहं जानामि, अहं लिखामि, अहं पठामि, अहं गच्छामि, अहं मन्दिरम् अगच्छम्, अहम् अवदम्। तर्हि अत्र सर्वत्र क्रियापदे कालपरिवर्तनं भवति, किन्तु एकं समानं पदं समानरूपेण एव तिष्ठति, तत्पदमस्ति अहम्। तर्हि सर्वत्र परिवर्तनम् आगच्छति, एतस्मिन् प्रथमे पदे परिवर्तनं नागच्छति। तर्हि अहं पदं कस्मै प्रयुक्तं वर्तते? अत्र अहं नाम कः? तर्हि अस्माभिः अहं नाम कः इत्यस्य यः अर्थः ग्राह्यः वर्तते, सः ग्राह्यः अर्थः मूलरूपेण परमात्मा इति अस्ति, ईश्वरः अस्ति। ब्रह्मेति परमात्मेति भगवान् इति शब्द्यते। श्रीमद्भागवत महापुराणे प्रथमस्कन्धे उक्तं वर्तते। एकः विभुः अस्ति, सः एवं प्रकारेण वक्तुं शक्नोति यदहम्। नान्यथा अस्माभिः यत्र यत्र यदा यदा उच्यते तदा तदा अहं बाल्यावस्थायाम् एतद् अकरवम्, अहं भागवत विद्यापीठे अपठम्, अहं विदेशम् अगच्छम्, अहं व्याख्यानं ग्रहीष्यामि, अहं विवेकचूडामणिरिति ग्रन्थस्य श्रवणं विधास्यामि। तर्हि एवं प्रकारेण विविधानि वाक्यानि सन्ति, किन्तु तत्र केनचित् कारणेन क्रियापदे परिवर्तनम् आगच्छति। अहमिति समानम् एकं पदं सर्वत्र अस्माभिः उच्यते, सर्वत्र इदं पदं तिष्ठति। तर्हि अहं भावः अत्र अस्ति। तर्हि एकः अहं भावः अस्ति अहङ्काररूपस्य, एकः अहं भावः अस्ति परमात्मनः, एकः अहं भावः अस्ति अज्ञानस्य। तर्हि एतद् अहं पदं वास्तविकरूपेण किम् अस्ति तद् निरूपयन्ति भगवत्पादाः। अतः अत्र उक्तं जानाम्यहं सर्वमिति प्रतीतिः। अस्माकं प्रतीतिः वर्तते, अनुभूतिः अस्ति, कदाचित् अनुभवः अस्ति यद् अहं जानामि। किन्तु भवान् किं जानाति? सः सर्वं जानाति। जानाम्यहं, गच्छाम्यहं, वदाम्यहं, लिखाम्यहं, किन्तु एतद् वाक्यं वास्तविकरूपेण कः वक्तुं शक्नुयात्? अस्मासु कश्चिदेकः तादृशः स्थितः अस्ति, सः वदति यदहं लिखामि, अहं खादामि, अहं वदामि, अहं गच्छामि। तर्हि कुतोऽहमादे क्षणिकस्य सिद्ध्येत्? एवं प्रकारेण इयम् एका मिथ्या धारणा एव वर्तते अहम् इत्यस्य। अस्माभिः यत्र यत्र अहं पदस्य प्रयोगः क्रियते तत्र तत्र प्रायः अहङ्काररूपस्य अहं शब्दस्य प्रयोगः अस्माभिः क्रियते। कोऽन्योऽस्ति सदृशं मया, कोऽन्योऽस्ति सदृशः, मादृशः अन्यः कः अस्ति इति धिया अस्माभिः यदा विचार्यते तदानीं तत्र कदाचित् अहङ्कारस्य भावः वर्तते। परमात्मा कथयति एतादृशस्य अहङ्कारस्य त्वया यावत् कालपर्यन्तं पोषणं क्रियते तावत् कालपर्यन्तम् अहं तव पोषणं न करिष्यामि, अपि तु अग्रे गत्वा त्वमेव ज्ञास्यसि यदिदं तव पोषणं नास्ति, तव शोषणम् अस्ति। अहंकार विमूढात्मा कर्ताहमिति मन्यते। तर्हि तत्रापि उक्तं कर्ता अहम् इति मन्यते, अहं कर्ता अस्मि इति। अहं कर्ता एतत्तु अनुचितं पदं वर्तते।
कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थस्तु ईश्वरः अस्ति, तर्हि अस्माभिः अहं कर्ता इति कथं वक्तुं शक्यते? न शक्यते। अत्र अहं पदस्य निरूपणम्, अहं पदार्थस्य निरूपणं कृतमस्ति। बहु उत्तमः अयम् एकः विषयः वर्तते। परमात्मा सर्वं सहते अहंकारः तादृशः अस्ति यस्य ग्रहणं सः न करोति। अतः अहं करोमि इति वृथाभिमान स्वकर्मसूत्रे ग्रथितो हि लोकः। तर्हि अहं करोमि एतादृशः भावः यदा दृढः भवति तदानीमेव सः अहंकारः भवति। अहं करोमि अहं करोमि अहं करोमि इति अहंकारः परमात्मना क्रियते। ईश्वरः कृपां करोति, विभोः अनुग्रहः अस्ति इति कृत्वा एतद् भवति। एतादृशः एकः अनन्याश्रयरूपस्य भावस्य यदा अस्माभिः उच्चारणं क्रियते चेत् कालक्रमेण अहंकारः नष्टः भवति। अहं किं कर्तुं शक्नुयाम्, मम किं सामर्थ्यं, मत्तः किं भवेत्, किमपि न। तर्हि अत्र एवं प्रकारेण अहं भावस्य अहं बाल्यावस्थायाम् एतद् अपठम्, अहं युवावस्थायाम् एतद् पाठयामि, अहं वृद्धावस्थायाम् एतद् विधास्यामि। तर्हि अत्र एवं प्रकारेण सर्वेषु वाक्येषु अवस्था परिवर्तनं भवति, किन्तु सर्वासु अवस्थासु अहं समानः एव वर्तते। अहं बालकः आसम्, अहं युवकः अस्मि, अहं वृद्धः भविष्यामि, एवं प्रकारेण उच्यते चेदपि तत्र अहमिति पदं समानम् अस्ति। अतः सर्वासाम् अवस्थानां ज्ञानं कः करोति? अहम् इति पदेन अवस्थाज्ञानं कस्मिन् वर्तते? अत्र परमसत्यरूपेण किम् अस्ति? कोऽयम् आत्मा, कोऽयं परमात्मा। अहम् इति पदेन यदि कश्चित् अर्थः अस्माभिः ग्राह्यः वर्तते चेत् सः अर्थः अस्ति ईश्वरः। अर्थात् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति। तर्हि तत्रापि हृदि ईश्वरः एव स्थितः वर्तते। केन कश्चित् देवः मम हृदि स्थित्वा किमपि कारयति तदहं करोमि। अहं व्याख्यानं स्वीकरोमि, तर्हि अत्रापि अहं व्याख्यानं स्वीकरोमि इत्यस्य स्थाने किं वक्तव्यं भवति? मया व्याख्यानं स्वीक्रियते, ईश्वरः व्याख्यानं कर्तुं प्रेरयति। अहं न वदामि, कश्चित् वादयति। अहं न शृणोमि, कश्चित् श्रावयति। अहं न लिखामि, कश्चित् लेखयति। अहं न गच्छामि, कश्चित् गमयति। एतादृशः भावः मूलरूपेण अस्माभिः वाग्व्यवहारे अपि स्थापनीयः भवति। यदि तद् न स्थापयामः चेत् अग्रे गत्वा सः अहंकारः दृढः भवति। पश्चात् अहंकार विमूढात्मा कर्ताहमिति मन्यते। पश्चात् सः यत्किमपि करोति अहं कृतवान् इति भावः एव आगच्छति। कश्चित् कारितवान् इति भावः न भवति, अहं कृतवान्। तर्हि अत्रापि सर्वासु अवस्थासु परिवर्तनम् आगच्छति, किन्तु एकस्मिन् पदे परिवर्तनं नास्ति, तत्पदमस्ति अहम्। तर्हि एवं प्रकारेण यत् परमं सत्यं किमस्ति तद् ज्ञेयमस्ति। अनुभवः कर्तव्यः भवति तस्य अहमिति पदस्य। अहं ब्रह्मास्मि इत्यत्र अहम् इत्यस्य कः अर्थः? तर्हि जीवात्मा एव परमात्मनि लीनः भवति, एतादृशः भावः स्वीकर्तव्यः वर्तते। शास्त्राणां निष्कर्षरूपं वाक्यं तु तत्त्वमसि इति वर्तते। अहं ब्रह्मास्मि इति अपि अस्ति, प्रज्ञानं ब्रह्म एतदप्यस्ति, अयमात्मा ब्रह्म एतदप्यस्ति। चतुर्णां वेदानां चत्वारि महावाक्यानि अस्माभिः समये समये स्मर्तव्यानि भवन्ति, किन्तु तेषु चतुर्षु वाक्येषु अपि अहं ब्रह्मास्मि इत्यत्र अहं पदेन अस्माभिः अहंकारः न प्रदर्शनीयः वर्तते। बृहदारण्यक उपनिषदि उक्तं वर्तते, अहं जानामि एतादृशं वाक्यं यः वदति सः वास्तविकरूपेण किमपि न जानाति। अहं न जानामि एवं प्रकारेण कश्चित् वदति सः सर्वं जानाति, किन्तु अहं न जानामि
इति वाक्यम् उक्त्वा अहं जानामि एतादृशः भावः प्रकटनीयः वर्तते, कारणं बृहदारण्यकोपनिषदि तथा उक्तमस्ति इति धिया अहं न जानामि एतादृशं विचिन्त्य वदति चेत् सः परममूर्खः अस्ति। बहु उत्तमः तत्र संवादः प्रदत्तः वर्तते। तर्हि परम्परायां प्रायः महापुरुषाणां स्वभावः एतादृशः भवति। ते जानन्ति सर्वं, न वदन्ति सर्वं, वदन्ति सर्वं, न कथयन्ति सर्वं, कथयन्ति सर्वं, अहं न कुर्वन्ति, अहङ्कारं न निरूपयन्ति, न प्रतिपादयन्ति। न प्रतिपादयन्ति अर्थात् गोपयन्ति इति न भवति अहङ्कारः। ते निर्मलाः भवन्ति, रुजवः भवन्ति, सरलाः भवन्ति। यादृशं तेषां स्वरूपमस्ति तादृशमेव ते प्रतिपादयन्ति। मिथ्या आडम्बरः नास्ति, दम्भः नास्ति, एवं च वास्तविकरूपेण अस्ति अज्ञानं, किन्तु ज्ञानरूपेण ते प्रतिपादनं कुर्वन्ति, तादृशः तेषां स्वभावः न भवति। यत्र न जानन्ति तत्र प्रेम्णा कथयन्ति, न जानामि। अन्यथा केचन ज्ञानिनः तादृशाः भवन्ति, ते विचारयन्ति समाजे मम प्रतिष्ठा तु ज्ञानीरूपेण वर्तते, यदि अहं न जानामि एवं वक्ष्यामि चेत् तु मम अवहेलना भविष्यति, सर्वे किं विचारयिष्यन्ति। अस्माभिस्तु विचारितमासीत् यदयं सर्वं जानाति, अयं तु वदति अहम् एतद् न जानामि। न जानामि चेत् न जानामि। अज्ञानस्य स्वीकृतिः अपि ज्ञानस्य प्रथमं सोपानं वर्तते। अतः अज्ञानस्य स्वीकारः अपि कर्तव्यः, यद् मयि इदम् अज्ञानमस्ति इति। एकः एव पूर्णज्ञानी अस्ति, सः सर्वज्ञः अस्ति। जीवस्तु अल्पज्ञः अस्ति। एकः विभुः सर्वज्ञः अस्ति, सः सर्वं जानाति। तर्हि अस्माभिः यावत् ज्ञायते ततोप्यधिकं ज्ञानं तादृशमस्ति यस्य ज्ञानस्य ज्ञानं नास्ति। अस्माकं मस्तिष्के यावन्तः श्लोकाः सन्ति, यस्य ग्रन्थस्य यावत् ज्ञानमस्ति ततोप्यधिकं ज्ञानं तादृशमस्ति यदि इतोपि जगति विद्यमानं वर्तते, किन्तु अस्माकं मस्तिष्के तद् नास्ति। अर्थात् ज्ञानस्य प्राप्तस्य ज्ञानस्य तुलनायाम् अप्राप्तस्य ज्ञानस्य विस्तृतता अधिका वर्तते। अतः समये समये पूज्याः गुरवः कथयन्ति, यदि मनसि एकवारं तादृशः विचारः आगच्छति यद् मयि तु बहु सम्यक् ज्ञानं वर्तते, तस्मिन् समये एकवारं ग्रन्थालयं गत्वा ग्रन्थाः द्रष्टव्याः। बहवः ग्रन्थाः तादृशाः सन्ति येषां ग्रन्थानां नाम, कः कविः, एवं च कः प्रतिपाद्य विषयः, एकस्यापि विषयस्य ज्ञानं नास्ति। ग्रन्थस्य नाम अपि अस्माकं स्मरणे नास्ति, एतस्य ग्रन्थस्य कः कविः, कस्मिन् समये जातः, एवं च कः ग्रन्थः लिखितः, एवं च एतस्मिन् ग्रन्थे कः विषयः प्रतिपादितः इत्यस्य ज्ञानं न भविष्यति। अतः ग्रन्थान् विलोक्य ज्ञानं भविष्यति। बहवः ग्रन्थाः तादृशाः सन्ति येषां ग्रन्थानां ज्ञानं मयि नास्ति। तदानीं ज्ञानं भविष्यति यद् मयि यद् ज्ञानमस्ति तत्तु स्वल्पम् अस्ति। इतोपि अधिकं ज्ञानं तु मम नेत्रयोः पुरस्ताद् वर्तते, यद् ज्ञानं मयि नास्ति। यदा किञ्चित् ज्ञोऽहं, राजर्षि भर्तृहरिः कथयति, तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः। किन्तु कदा, तर्हि तत्र एकं पदं बहु सम्यक् प्रतिपादितं वर्तते, यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतं। यथा यथा महापुरुषाणां सङ्गमः भवति, यथा यथा ज्ञानिपुरुषाणां सङ्गमः भवति, तदा तदा ज्ञातुं शक्यते मयि तु बहु अज्ञानमस्ति। ज्ञानिनां श्रवणं कृत्वा अस्माकम् अज्ञानम् अस्माभिः आच्छादयितुं प्रयासः क्रियते वा स्वीकर्तुम् अवसरः अपि भवति। कश्चित् महापुरुषः सम्यक् प्रकारेण विषयम् उपस्थापयति, विविधसन्दर्भपूर्वकं कदाचित् शोधपत्रं लिखति, कदाचित् ग्रन्थं लिखति, कदाचित् भाषणं व्याख्यानं प्रवचनं च करोति, कदाचित् कथानकं कथयति, तदानीम् अस्माभिः तत् स्वीकर्तव्यं भवति। बहु सम्यक् प्रकारेण अयं महापुरुषः सम्यक् प्रतिपादयति, एतादृशं तु मयि किमपि नास्ति। तर्हि कस्य गर्वः? अहं पदस्य ज्ञानम् अपि पर्याप्तं वर्तते।
अतः भगवत्पादैः अयं विषयः स्वीकृतः स्यात्। अन्यत् किमपि त्वं जानासि वा न जानासि भवतु त्वयि आधारः वर्तते, किन्तु अहं पदस्य ज्ञानं त्वया प्राप्तव्यं भवति। अतः अत्र अहं पदार्थस्य निरूपणं कृतं वर्तते। ततः अग्रे भगवत्पादः पुनः अन्यस्मिन् श्लोके कथयति, अहं पदार्थस्त्वहमादिसाक्षी नित्यं सुषुप्तावपि भावदर्शनात् ब्रूते ह्यजो नित्य इति श्रुतिः स्वयं तत्प्रत्यगात्मा सदसद्विलक्षणः। तदेव छन्दः, यस्य छन्दसः अस्माभिः यः वा परयः चर्चा कृता आसीत्, यः एव चर्चा कृता आसीत्, परयः न। अहं पदार्थः पदच्छेदः, अहं पदार्थः तु अहम् आदिसाक्षी नित्यं सुषुप्तौ अपि भावदर्शनात् ब्रूते हि अजः नित्यः इति श्रुतिः स्वयं तत् प्रत्यगात्मा सत् असद् विलक्षणः सदसद् विलक्षणः आत्मा इति पदच्छेदः। किं कथयति इदानीम् अयं श्लोकः? तर्हि श्लोकः वदति, श्लोके भावार्थः भवति। यदि अस्माकं संवादः श्लोकेन सह भवति चेत् श्लोकः अपि अस्माभिः सह वार्तालापं करोति, किन्तु तादृशी अवस्था अस्माभिः प्राप्तव्या भवति यत् श्लोकः किमपि कथयति। अर्थग्रहणं पदच्छेदः यद् लिखितमस्ति, अन्वयः कृतः अस्ति, तत्र यद् निरूपणं कृतमस्ति तत्तु पठित्वा ज्ञानं भवति, किन्तु आदौ मूलरूपेण श्लोकः किं वदति तदस्माभिः ज्ञेयं भवति। तर्हि अत्र यथार्थरूपेण अहं पदस्य ज्ञानं प्राप्तव्यम् इति एतस्य प्रकरणस्य तात्पर्यम्। इदं प्रकरणं तत् कथयति। किं कथयति? अहं पदार्थनिरूपणम् इति विषयः न विस्मर्तव्यः। अतः एतस्मिन् श्लोकेपि आदौ एव अहं पदं प्रयुक्तं वर्तते। अग्रे अस्माभिः यः श्लोकः पठितः, पूर्वपठितः श्लोकः, तत्र तृतीयचरणे वर्तते जानाम्यहम्। एतेषु श्लोकेषु अहं पदं प्रयुक्तं वर्तते भगवत्पादैः। तर्हि अत्र किं कथयति? तर्हि अहम् अहङ्कारं करोमि, किन्तु एतद् न विस्मर्तव्यं यद् मम अहङ्कारस्यापि कश्चित् साक्षी अस्ति, सोऽपि कथयति अहम्। तर्हि सः अहं कः? सः अहं कः? तर्हि सः ईश्वरः। यः ईश्वरः अस्माकम् अहङ्कारस्यापि साक्षी अस्ति। अस्माभिस्तु अहङ्कारः क्रियते, एवं च कश्चित् कथयति न अहम् अहङ्कारं न करोमि। तर्हि शास्त्रं कथयति एतादृशं वाक्यमपि अहङ्कारपूर्णम् अस्ति। एतस्मिन् वाक्येपि अहङ्कारः ध्वनितः वर्तते। अहं किमपि एतस्मिन् विषये न जानामि चेत् निर्मलतया कथयति चेत् अज्ञानं स्वीकरोति, किन्तु कश्चित् कथयति न न मयि अहङ्कारः नास्ति, तर्हि तत्र अहङ्कारः अस्ति। अस्मासु अहङ्कारः नास्ति इत्यस्य प्रमाणपत्रम् अस्माभिः न देयं भवति, अन्यः कश्चित् दातुं शक्नोति। सोऽपि सः प्रबुद्धः अस्ति चेत्, सर्वेपि सामाजिकाः सांसारिकाः अस्माकं विषये निरहङ्कारस्य प्रमाणपत्रं दास्यन्ति इति भावः न कर्तव्यः। कारणं सर्वे न जानन्ति। ये ज्ञानिनः सन्ति ते जानन्ति अहङ्कारस्य स्वरूपं किम् अस्ति। अहम् इत्यस्य पदस्य यथार्थरूपं किं तदपि ते जानन्ति, अहङ्कारस्य स्वरूपं किम् अस्ति तदपि ते जानन्ति इति कृत्वा ते एव कथयन्ति। यथा पूज्यानां दादाजी चरणानां श्रीकृष्णशङ्करशास्त्रीवर्याणां पूज्यपादानां विषये अस्माभिः बहूनां मुखात् श्रुतं यत् तेषां जीवने अस्माभिः अहङ्कारः न दृष्टः। तर्हि महापुरुषाः आचार्यकुलपरिवारस्य सभ्याः पूज्यचरणाः आचार्यचरणाः वल्लभकुलपरिवारस्य सर्वेपि मान्यवराः आचार्याः यदा यदा भगवद्विद्यापीठं समायान्ति स्म तदा तदा पूज्यानां दादाजी चरणानां जीवनं दृष्ट्वा ते अवोचन् यद् एतेषां जीवने अस्माभिः अहङ्कारः न दृष्टः। बृहती इयं संस्था संस्थापिता, तथापि यदा सः स्वकुटीरात् मन्दिरं प्रति गच्छति कया सरलरीत्या सः गच्छति, अकिञ्चनः अयं जनः। तर्हि एवं प्रकारेण महापुरुषाणां मुखाद् अस्माभिः श्रुतं यद् एतेषु महापुरुषेषु अहङ्कारः अस्माभिः न विलोकितः। तर्हि तदेकं प्रमाणपत्रं वर्तते। अस्माभिः यदि स्वयं प्रमाणपत्रं दीयते
यद् मयि अहङ्कारः नास्ति इति अहं वास्तविकरूपेण स्पष्टं जागृतावस्थायां कथयामि न, एतत् प्रमाणभूतं तत्त्वं नास्ति। वर्तमानकाले भवतु कर्गजेषु अस्माभिः सेल्फ् अटेस्टेड् स्वयं प्रमाणपत्रं देयं भवति, किन्तु एतस्मिन् विषये स्वयं प्रमाणपत्रं न चलति। एका तु अस्माभिः अनुभूतिः कर्तव्या भवति यद् मयि अहङ्कारः नास्ति। द्वितीयम् एतद् वाक्यं स्वमुखात् न वक्तव्यं भवति। तृतीयं कश्चित् प्रबुद्धपुरुषः वदति यद् एतस्मिन् अहङ्कारः नास्ति चेद् एव एतत् त्रयं सिद्धं भवति, साम्यं भवति चेत् स्वीकर्तव्यं भवति। नान्यथा समये समये यदि अस्माभिः परीक्षणं क्रियते चेद् अस्मासु अहङ्कारस्तु ध्वनितः भवति। पञ्चशाः छात्राः उपविष्टाः सन्ति, तेषु छात्रेषु यदि कश्चित् गुरुः कस्यचित् एकस्य छात्रस्य भर्त्सनां करोति, प्रताडयति सर्वेषां छात्राणां मध्ये एव, चेदपि सः छात्रः विचारयति यद् मम अत्र अवमाननं कृतम्, अपमानं कृतम्, तर्हि केन कारणेन एतादृशः विचारः आगतः यद् अपमानः वा अपमाननं, तर्हि अहङ्कारत्वात्। नान्यथा गिरिभिर्गुरूणां परुषाक्षराभिः तिरस्कृता यान्ति नरा महत्त्वम्। तत्र पण्डितराज जगन्नाथः कथयति तिरस्कृता यान्ति नरा महत्त्वं। कश्चित् गुरुः प्रताडयति, भर्त्सयति, ताडयति, क्रुध्यति चेत् छात्रेण मनसि हर्षः कर्तव्यः भवति, किन्तु वर्तमानकाले तथा न भवति। किमर्थं? जनेषु छात्रेषु बाल्यावस्थायाम् एव तैः अहङ्कारः पोषितः वर्तते, तेन कारणेन सः दुःखी भवति। तस्य दुःखस्य कारणं किम् अस्ति? गुरुभिः प्रताडितः इति दुःखस्य कारणं न, किन्तु सर्वेषां सान्निध्ये सर्वेषाम् उपस्थितौ प्रताडितः इति कृत्वा मम अवमाननं जातम्। अत्र अवमाननस्य का त्वया व्याख्या कृता? गुरुणा प्रताडितः इति त्वया गर्वः कर्तव्यः भवति, तत्र त्वया निन्दा क्रियते। वर्तमानकाले छात्राः केचन तादृशाः भवन्ति, नान्यथा अस्माकं विद्यार्थी अवस्थायां तु गुरुजी वा गुरुः प्रताडयति, भर्त्सयति, ताडयति चेत् सः छात्रः विचारयति अद्य गुरुणा मयि कृपा कृता। सः जानाति क्रोधोऽपि देवस्य वरेण तुल्यः, एतादृशस्य वाक्यस्य स्मरणं भवति। सः जानाति मयि प्रताडनं कृतम्, अर्थात् मयि काचित् अपेक्षा वर्तते, मयि काचित् संभावना अस्ति इति गुरुः पश्यति इति कृत्वा तेन प्रताडितोऽहम्। तर्हि वर्तमानकाले यदहम् एकं दूषणं पश्यामि, संस्कृतविश्वविद्यालये एतद् भवति इति न, सर्वत्र सर्वेषु विद्यालयेषु बाल्यावस्थायामेव छात्राणां, छात्रस्य वा पुत्रस्य वा पुत्राणां ईगो हर्ट् भवति, अहङ्कारः बहु ध्वनितः भवति। तर्हि विचारः कर्तव्यः यद् अस्याम् अवस्थायाम् एतादृशः एतावान् अहङ्कारः अस्ति, अग्रे गत्वा एतस्य किं भविष्यति? किमपि न स्वीकरोति, किमपि न शृणोति। अस्माभिस्तु पठ्यते वर्तमानपत्रेषु एवं च समाचारपत्रेषु अस्माभिः पठ्यते, पित्रा वा मात्रा केवलम् उक्तम् इदानीं त्वया गृहकार्यं कर्तव्यमस्ति, जङ्गमदूरवाणीयन्त्रं त्यज। एतद् वाक्यं श्रुत्वा अपि सः बहु दुःखी भवति, एवं च आत्महत्यां करोति। तर्हि इदानीं ये केचन आत्महत्यां कर्तुं प्रवृत्ताः भवन्ति वा विचारं कुर्वन्ति, तस्य एकः अर्थः भवति बहु अहङ्कारः पोषितः वर्तते तैः। भवन्तः सर्वेपि जानन्ति, अस्माभिस्तु ज्ञायते बाल्यावस्थायां सम्यक् प्रकारेण ताडनं जातं वर्तते। वर्तमानकाले यदि तादृशं ताडनं कश्चित् पिता वा काचित् माता करोति चेत् सः पुत्रः वा सः बालकः किं कर्तुं शक्नुयात्? किं करिष्यति? गृहं त्यक्त्वा गमिष्यामि, इतः परम् एतादृशं भविष्यति चेत् यत्किमपि भविष्यति, एवं प्रकारेण सन्मुखे एव सर्वं प्रलपति, सर्वं वदति। अस्माभिः विलोक्य आश्चर्यम् अनुभूयते यद् एतावान् अहङ्कारः। तर्हि यैः छात्रैः वा यैः पुत्रैः बाल्यावस्थायां सम्यक् प्रकारेण गुरोः, मातुः, पितुः वा कश्चित् स्नेहिजनस्य प्रताडनं प्राप्तमस्ति चेत् स एव अग्रे गत्वा उज्ज्वलः भवति इति कृत्वा तत्र पण्डितराज जगन्नाथः कथयति तिरस्कृता यान्ति नरा महत्त्वम्।
किन्तु अहङ्कारः पुष्टः अस्ति इति कृत्वा एतत् किन्तु शास्त्राणि श्रुत्वा महापुरुषाणां जीवनं दृष्ट्वा दर्शं स्मारं स्मारम् एवं प्रकारेण यदि सः जीवति पश्यति साक्षीभावेन अर्थात् महापुरुषाणां जीवनात् आचरणात् शास्त्रात् ग्रन्थात् पुराणानाम् उदाहरणेभ्यः यदि शिक्षां प्राप्नोति चेत् बाल्यावस्थायां सः ज्ञातुं शक्नुयात् यद् अयं मम एकः अहङ्कारः अस्ति एतस्य मया पोषणं कर्तव्यं नास्ति मया अहं पदं प्राप्तव्यम् अस्ति किन्तु तद् अहं पदं भिन्नं वर्तते अहङ्कारे प्रयुक्तम् अहं पदं मया न स्वीकर्तव्यं वर्तते किन्तु अहं ब्रह्मास्मि इत्यत्र यद् अहं पदमस्ति तत् पदं मया स्वीकर्तव्यं वर्तते अहमेव किमर्थम् एतावन्तः छात्राः आसन् अहमेव किमर्थम् एतादृशः प्रश्नः न कर्तव्यः मयि अनुग्रहः अस्ति इति कृत्वा अहं प्रताडितः मयि रोषः कृतः नान्यथा इदानीं कस्य हृदि तादृशः भावः भवति सर्वेपि विचारयन्ति तेन यथा यद् कर्तव्यमस्ति तत् करोतु स्वातन्त्र्यमस्ति तव जीवनमस्ति अहं किमर्थं पश्यामि किन्तु पुराकाले पुत्रवत् गुरुभिः पालिताः वर्तमानकाले संस्कृतपरम्परायां पाठशालासु संस्कृतविश्वविद्यालये इतोपि सुयोग्यं वातावरणमस्ति यदि अस्माभिः कश्चित् छात्रः तेन प्रकारेण भर्त्सितः चेदपि सः तावान् उद्विग्नः न भवति तस्य अहङ्कारः तावान् ध्वनितः न भवति व्यक्तः न भवति सः जानाति किमर्थं गुरुभावः अस्ति इति कृत्वा गुरुकुले पुराकाले गुरुकुलेषु एतादृशस्य भावस्य आरोपणं गुरुभिः कृतमासीत् समये समये अतः छात्रैः तादृशं किमपि तस्मिन् समये न कृतं वयं जानीमः यावन्ति शास्त्राणि अस्माभिः पठितानि सन्ति यावन्ति शास्त्राणि अस्माभिः श्रुतानि सन्ति तत्र एकस्मिन्नपि शास्त्रे तादृशः एकोपि प्रसङ्गः अस्माभिः अद्यावधि न श्रुतः यत्र केनचित् पित्रा काचित् मात्रा कश्चित् पुत्रः प्रताडितः केनचित् गुरुणा कश्चित् शिष्यः प्रताडितः एवं च तेन आत्महत्या कृता स्यात् आत्महत्यायाः प्रसङ्गः अस्माभिः शास्त्रे न पठितः उद्दालकस्य आरुणेः प्रसङ्गः वर्तते गुरुभिः प्रताडितः किन्तु सः तत्रैव गत्वा जलं रोद्धुं स्वशरीरं समर्पितवान् सः कथयति मम गुरोः आदेशः वर्तते मया यथा कथमपि कर्तव्यमस्ति गुरोः वचनं पालयितुं छात्रस्य कदाचित् नेत्रयोः दृष्टिः गता सः नेत्राभ्यां द्रष्टुम् अशक्तः जातः किन्तु तथापि तेन आक्षेपः गुरौ न कृतः वर्तमानकालेपि केनचित् छात्रेण सह यदि अस्माभिः एवं प्रकारेण गुप्तरूपेण काचित् शिक्षा तथा दीयते चेत् सः छात्रः तथा विचारयति मम कः दोषः अस्ति मम कुत्र क्षतिः अस्ति येन गुरुः मया सह एवं प्रकारेण व्यवहरति मया सह न वदति मह्यं न सेवां ददाति मह्यं न किमपि कथयति तर्हि सः आत्ममूल्याङ्कनं करोति किन्तु अन्यस्य संकायस्य यदि कश्चित् छात्रः भवति चेत् सः किं विचारयति तस्य तु अवमाननं जातमिति विचिन्त्य सः यत्किमपि कर्तुं प्रवृत्तः भवति अतः भगवत्पादैः अत्र इदम् उत्तमं प्रकरणं निरूपितं वर्तते यद् अहं पदार्थस्य निरूपणम् अस्माभिः अहम् इति पदं ज्ञेयं भविष्यति तर्हि अत्र पुनः उक्तं यद् वास्तविकरूपेण अहम् इति पदे अहङ्कारः अस्ति वा अहम् इति पदे अस्मासु यः परमात्मा स्थितः वर्तते सः परमात्मा वदति यद् अहम् इति अहम् इति पदस्य मूल्याङ्कनं तस्मिन् विषये इदं प्रकरणम् कीदृशः सूक्ष्मः विषयः भगवत्पादैः स्वीकृतः वर्तते अहं तु चकितः अस्मि तर्हि अत्र यद् एकम् अहं तत्त्वं नैरन्तर्येण नित्यं तिष्ठति तद् अहं ब्रह्मास्मि इत्यत्र परमात्मना यद् एकोऽहं बहुस्यां प्रजायै इत्यत्रापि अहं पदं प्रयुक्तं वर्तते तर्हि तत्र अहम् इति पदेन कः अभिव्यक्तः भवति तर्हि तत्र परमात्मा तर्हि अहम् इति पदस्य अत्र तु बहवः श्लोकाः सन्ति सर्वेषां श्लोकानां निरूपणं कृत्वा एव निष्कर्षरूपेण किमपि वक्तव्यं भवति किन्तु तथापि एकः भावः हृदि उत्तिष्ठति
इति कृत्वा कथयामि। अहम् इति पदं परमात्मानं विहाय अन्यः कश्चिदपि वक्तुं न शक्नोति, न वक्तव्यं भवति इति कदाचित् निष्कर्षरूपेण एतस्मात् प्रकरणात् निर्गमिष्यति। अहम् इति पदं यदा यदा अस्माभिः यत्र यत्र श्रूयते तत्र तत्र अहम् इति पदेन परमात्मा एव स्वीकर्तव्यः भवति। कारणं बहवः अर्थाः कदाचित् स्युः अहम् इति पदस्य, तत्र द्वौ अर्थौ महत्त्वपूर्णौ भविष्यतः। एकः अर्थः अहम् इत्यत्र अहङ्कारः, यः स्वयं वदति अहङ्कार विमूढात्मा कर्ताहमिति मन्यते इति अहङ्काररूपस्य कर्तृपदस्य कर्तृरूपस्य तत्र प्रयोगः कृतः वर्तते। यद् अहं कर्ता, अहं करोमि, मां विहाय अन्यः कर्तुं कः शक्नुयात्, एतादृशः भावः सः अहङ्कारः इति एकम् अहं पदम्। एवं च द्वितीयम् अहं पदम् अर्थात् अहं ब्रह्मास्मि इत्यत्र परमात्मा एव सर्वमस्ति। एकः अहं बहुस्यां प्रजायै, अहं प्रजायै अहम् एकः एव अस्मि, किन्तु विविधानि रूपाणि धृत्वा अहम् आगच्छामि, अहमेव आगच्छामि इति परमात्मा वदति। अहमेव आगच्छामि, किन्तु अत्र तु अहमेव आगच्छति अर्थात् अहङ्कारः एव आगच्छति। तर्हि एतस्य अस्माभिः मूल्याङ्कनं कर्तव्यं वर्तते। अतः अत्र उक्तं श्रुतिः स्वयं वदति, अत्र उक्तं ब्रूते हि यजोनित्य इति श्रुतिः स्वयं श्रुतिः कथयति। किं कथयति श्रुतिः? यत् परमात्मा अजन्मानो लोकाः किमवयववन्तोऽपि जगताम्। तर्हि अजन्मानो लोकाः, परमात्मा अजन्मा अस्ति, अर्थात् जन्म ग्रहणं कृत्वा सः आगच्छति इति न, आगच्छति तथापि गच्छति, तथापि सः नित्यः। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत, एवं प्रकारेण सः आगच्छति आगच्छति गच्छति, किन्तु तथापि सः नित्यं तिष्ठति। रामः गतः, कृष्णः गतः, बलरामः गतः, परशुरामः गतः, वामनः गतः, नृसिंहः गतः, सनत्कुमारः गतः, नारदः गतः, धन्वन्तरी गतः। तर्हि अयम् अवतारः गतः, अयम् अवतारः गतः। इदानीम् अनवतारदशायां भूमौ एकः अपि परमात्मनः अवतारः नास्ति, तथापि सः नित्यः अस्ति। तर्हि सः अहम् इति अत्र वक्तुं शक्नुयात्। तर्हि सः परमात्मा स्थूलात् सूक्ष्माद् विलक्षणः इति, तत्प्रत्यगात्मा सदसद् विलक्षणः, सर्वेषु शरीरेषु आत्मतत्त्वरूपेण सः विद्यमानः अहम् इति वाक्यं सम्यक् प्रकारेण वक्तुं सः एव शक्नुयात्, अन्यः कश्चित् न शक्नोति। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव द्वाभ्यां श्लोकाभ्यां विरामं प्राप्नोति। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ